प्रवृत्तिः क्रियमाणा विद्यते तद्वदेव मयापि शिवरामभट्टमहाभागानाम् आदेशेनैव केचन ग्रन्थाः अवलोकिताः। तत्रापि कौटलीय अर्थशास्त्रस्य बहवः ग्रन्थाः उपलभ्यन्ते। तत्र विदुषां योगदानं तु विशिष्टं विद्यते। यथा क्षमाशास्त्रिणः वा भवन्तु, NS वेङ्कटनाथाचार्याः वा भवन्तु, अन्ये बहवः सन्ति। तैः विशेषरूपेण अत्र परिश्रमः विहितः विद्यते। तत्रापि ग्लोसरीस् सङ्ग्रहः इति अधुना अस्माभिः मणि प्रवृत्तमस्ति। यथा पूर्वाचार्यैः तस्मिन् विषये यः परिश्रमः विहितः तन्मार्गे यदि वयं गच्छामः तर्हि अस्माकं कार्यं सुकरं भवति। तदर्थं कौटलीय अर्थशास्त्रस्य विशेषतः पारिभाषिकपदानां संग्रहः दृश्यते NS वेङ्कटनाथाचार्याणां यत् सम्पादितं ग्रन्थं विद्यते। ते तु मैसूरुनगरे ORI मध्ये प्राच्यसंशोधनकेन्द्रे ते रिसर्च् स्कालर् आसन्। तैः महता परिश्रमेण एतत् कार्यं विहितमस्ति। तदेव आदर्शरूपेण स्वीकृत्य केचन विषयाः मया सन्ति। अतः नायं परिश्रमः मदीयः, आचार्याणामेव अयं परिश्रमः, तत् केवलं भवतां पुरस्तात् इति आदौ विज्ञापनं करोमि अहं। क्रमशः वयं किञ्चित् चिन्तनं कुर्मः। अर्थशास्त्रं नाम किं भवति? यद्यपि भारतीयज्ञानपरम्परायां नीतिशास्त्रम् इति प्रसिद्धमस्ति। किं नाम नीतिशास्त्रम् इति जिज्ञासा जायते। नीतिशास्त्रं नाम तत्र शास्त्रत्रयम् अन्तर्भवति नीतिशास्त्रे। अर्थशास्त्रं, राज्यशास्त्रं, समाजशास्त्रम्, एतत् त्रितयं मिलित्वा नीतिशास्त्रम् इति कथ्यते। तर्हि नीतिशास्त्रं नाम किं? किमर्थं तत् प्रवृत्तं शास्त्रम् इत्युक्ते मानवजीवनस्य मार्गदर्शकं नीतिशास्त्रम्। मानवः कथं वा स्वकीयं व्यक्तित्वविकासनं कुर्यात्, कथं वा समाजजीवनं कुर्यात्, सामाजिकसम्बन्धः तस्य कथं वा भवति, परस्परसहकारभावः कीदृशः भवति, किं सर्वेपि स्वतन्त्राः भूत्वा जीवनं निर्वोढुं शक्नुवन्ति वा इति चेत् नैव। तत्तु गृहादारभ्य देशपर्यन्तं यदि वयं परिशीलनं कुर्मः, गृहस्यापि कश्चित् अधिपतिः भवति, ज्येष्ठः कश्चित् भवति, तद्वचनं सर्वेपि अनुसरन्ति। यथा तद्वदेव देशपर्यन्तं, प्रपञ्चपर्यन्तं, तथा अखण्डभूखण्डपर्यन्तं यदि वयं परिशीलनं कुर्मः, कश्चित् तत्र नियन्त्रकः अवश्यं भवति इति कृत्वा तच्च नियन्त्रणं केन रूपेण भवति इत्यत्र राज्यशास्त्रं प्रवृत्तमस्ति। अस्तु, राज्यशास्त्रं कथं प्रवर्तते इत्युक्ते अर्थशास्त्रं विना राज्यशास्त्रं न कदापि चलति अग्रे। न केवलम् अर्थशास्त्रं, समाजशास्त्रमपि अपेक्षते। एवम् एतत् त्रितयं मिलित्वा मानवजीवनस्य अपेक्षिता काचित् नीतिः अत्र सम्पादिता विद्यते। तदर्थं नीतिशास्त्रम् इत्युक्ते राज्यशास्त्रम्, अर्थशास्त्रं, समाजशास्त्रं। भारतीयज्ञानपरम्परायां यदि वयम् अवलोकनं कुर्मः, तत्र प्रधानतया बृहस्पतिनिरूपितं शास्त्रं भवति। तदनन्तरं महाभारते वा कौटिल्यशास्त्रं वा भवतु, अन्यानि बहूनि शास्त्राणि अनन्तरम् उपशास्त्राणि तानि प्रवृत्तानि सन्ति इति तु विदितमेव अस्माकम्।
तर्हि अधुनातनकाले किं तत् प्रवर्तते वा इति कश्चन प्रश्नः भवति। न इति सम्पूर्णतया वक्तुं न शक्नुमः, यतोहि पूर्व आचार्यैः निर्मितानि यानि शास्त्राणि सन्ति तेषामेव कथञ्चित् रूपान्तरेण प्रवृत्तिः अधुना दृश्यते लोके। परन्तु आधुनिक राज्यशास्त्रं वा भवतु, आधुनिक अर्थशास्त्रं वा भवतु, आधुनिक समाजशास्त्रं वा भवतु, कथं वा प्राचीन अर्थशास्त्रं समाजशास्त्रं राज्यशास्त्रम् अवलम्बते इति अस्माभिः तदपि यदि तोलनेन अध्ययनं क्रियते, तुलनात्मक अध्ययनं तत्र क्रियते, स्पष्टतया अस्माकं तत्र ज्ञानं भवति। अवश्यम् अत्र प्रायः 500 अंशाः अत्र उपलभ्यन्ते इति वक्तुं शक्नुमः। तर्हि पारिभाषिकपदानां चिन्तनं द्वेधा सम्भवति। अधुना अर्थशास्त्रम् उद्दिश्य एव यदि वयं चिन्तनं कुर्मः, पारिभाषिकशब्दानां तत्र चिन्तनं द्वेधा सम्भवति। यत् आधुनिक राज्यशास्त्रं समाजशास्त्रम् अर्थशास्त्रं विद्यते, यतोहि अहं त्रयमपि अत्र उल्लिखन् अस्मि। किमर्थम् इत्युक्ते कौटलीय अर्थशास्त्रे समाजशास्त्रमपि विद्यते, कौटलीय अर्थशास्त्रे राज्यशास्त्रमपि विद्यते, अर्थशास्त्रमपि विद्यते। अतः एकं विहाय अन्यत् शास्त्रं कदापि न प्रवर्तते इति कृत्वा कौटिलीय अर्थशास्त्रे एतत् त्रितयमपि सङ्गतं विद्यते इति त्रितयमपि अहम् उल्लिखन् अस्मि। अस्तु, तर्हि अत्र आधुनिक राज्यशास्त्रे समाजशास्त्रे अर्थशास्त्रे एवं प्राचीन राज्यशास्त्रे अर्थशास्त्रे समाजशास्त्रे कति वा विशिष्टपदानि अस्माकं पुरतः दृश्यन्ते इति यदि वयं चिन्तनं कुर्मः, प्रायः कौटिलीय अर्थशास्त्रे यथा NS वेङ्कटनाथाचार्यैः सङ्ग्रहः कृतः, प्रायः 3000 शब्दाः तत्र उपलभ्यन्ते। 3000 शब्दाः पारिभाषिकशब्दाः तत्र तैः सङ्गृहीताः सन्ति। तैरेव निर्वचनमपि दत्तं पारिभाषिकशब्दाः इत्यस्य। पारिभाषिकशब्दाः नाम कस्मिंश्चित् विशिष्टविद्याक्षेत्रे वा व्यवहारक्षेत्रे वा अथवा आध्यात्मिकशास्त्रेषु वा कानिचित् विशिष्ट पदानि प्रयुज्यन्ते। तेषाञ्च पदानाम् अर्थः तावत् तत्तत् शास्त्रेषु निश्चितः भवति, अपि च सुस्पष्टः भवति, विशिष्टार्थश्च भवति, यश्च शब्दः अधुनातन समाजे नोपयुज्यते साधारणतया। तादृशशब्दाः तत्र उपयुक्ताः भवन्ति। अपि च यस्य शब्दस्य नाम पारिभाषिकशब्दस्य अर्थनिरूपणार्थम् अनेकानि पदानि लौकिकव्यवहारे उपयुज्यन्ते, तेषां निरूपणं तावत् केवलं सूक्ष्मेण एकेनैव पदेन ते संग्रहं कुर्वन्ति, तस्य निरूपणं कुर्वन्ति। अतः पारिभाषिकशब्दानां निर्माणं तावत् एतदर्थमेव इति अहं भावयामि। यतोहि विस्तृतम् अर्थं सूक्ष्मैः पदैः निरूप्यते इति कृत्वा ते शब्दाः पारिभाषिकशब्दाः इति अस्माभिः वक्तुं शक्यते। अतः अस्माभिः अधुना यदि पारिभाषिकपदानां सङ्ग्रहः क्रियते कौटिल्य अर्थशास्त्रे, अयं नियमः अवश्यं तत्र अन्वेतव्यः भवति। नाम स शब्दः लोके अप्रसिद्धः विद्यते, अपि च बहुभिः पदैः तस्य अर्थविवरणं कर्तव्यं भवति इति, वाक्यरूपेण वा अथवा बहुभिः वाक्यैः वा तस्य एकस्य सूक्ष्मपदस्य अर्थविवरणं कर्तव्यं भवति इति यत्र भाति तादृशशब्दाः अस्माभिः सङ्ग्राह्याः भवन्ति इति चिन्तयितुं शक्यते। अतः अत्र पारिभाषिकपदानां लक्षणं नाम अन्यानि अपि लक्षणानि स्युः, मार्गदर्शकरूपेण नाम अधुना अस्माभिः
सङ्ग्रहसन्दर्भे पारिभाषिकपदसङ्ग्रहसन्दर्भे एतानि लक्षणानि अवश्यम् अवलोकनीयानि भवन्ति। विशिष्टशास्त्रेषु एव प्रयोगः, अर्थश्च निश्चितता तथा एकार्थता। नाम एकं पदम् एकस्मिन् शास्त्रे एकत्र प्रयुक्तं चेत् एकं पदम् अन्यत्र तदेव पदं विभिन्न अर्थे प्रयुज्यते चेत् तत् क्लेशाय कल्पते। अतः तस्मिन् शास्त्रे तच्च पदम् एकस्मिन् अर्थे एव बहुत्र प्रयुक्तं भवति इति तदपि एकं लक्षणमिति वक्तुं शक्नुमः। एवं शास्त्रीय व्यावसायिक संप्रेषणाय उपयोगिता, नाम शास्त्रीयचिन्तनानां संप्रेषणाय, अथवा यथा अधुना कोड वर्ड्स इति भवन्ति। कोड वर्ड्स इति, कोड वर्ड्स इत्युक्ते कोड इत्युक्ते तत्र नाम कूट शब्दाः, कूटशब्दाः इत्युक्ते तत्र सांकेतिकं भवति। तत्पदं केवलं सांकेतिकं भवति, तत् विस्तृतम् अर्थं निरूपयति। अतः तादृशरीत्या शास्त्रेषु वा यथा शास्त्रेषु वयं चिन्तयामः निरूपकत्वं निरूपितत्वं वा भवतु, अनन्तरम् अध्यास इति वा भवतु, तदनन्तरम् एवम् अनेके शब्दाः, समवाय इति वा भवतु। एवं समवाय इत्युक्ते कश्चन सम्बन्धः भवतु नाम, परन्तु तस्य विवरणं बहु दीर्घं भवति। कुत्र कुत्र समवायः भवति, कीदृशः सम्बन्धः भवति इत्यादिरीत्या विस्तृतरीत्या तस्य विवरणं देयं भवति इति कृत्वा तादृशशब्दाः तत्र भवन्ति। सामान्यभाषातः भिन्नार्थे प्रयोगः, तत्र अग्रे वयम् उदाहरणं पश्यामश्चेत् ज्ञायते। तत्र सामान्यभाषायां कश्चित् शब्दः एकस्मिन् अर्थे प्रयुज्यते, परन्तु शास्त्रे तावत् तद् भिन्नार्थे एव प्रायः प्रयुज्यते इति कृत्वा तादृशशब्दाः अपि पारिभाषिकशब्दाः इति व्यवहर्तुं शक्नुमः। यथा मया आदौ एव उल्लिखितं NS वेङ्कटनाथाचार्यैः सम्पादितं कौटिल्य अर्थशास्त्रम् इति, केवलं मूलमात्रं विद्यते, अन्ते पदकोशः, एवं कौटिल्य अर्थशास्त्रे प्रयुक्तानां नीतिवाक्यानाम्, एवं श्रुतिस्मृति प्रतिपादित निर्णयानां वा भवतु अथवा तत्त्वानां वा भवतु, कथं तत्र कौटिल्य अर्थशास्त्रे प्रतिफलितानि भवन्ति तानि तत्त्वानि इति, एवं बहुधा तैः विभागः कृतः विद्यते। तत्र तेषामेव इदं वाक्यं भवति। यतोहि कौटिल्य अर्थशास्त्रं वयं एकमुखेन यदि वयं पश्यामः अथवा एकया दृष्ट्या यदि वयं पश्यामः, तस्य अर्थः सर्वथा न ज्ञायते, क्लेशः एव जायते। अतः तत्र नैकदृष्ट्या तस्य अवलोकनं कर्तव्यं भवति। केचन शब्दाः भवन्ति कौटिल्य अर्थशास्त्रे तेषां पदानां स्वयं तत्र विवरणम् उपलभ्यते, तत्रैव मूलग्रन्थे एव विवरणम् उपलभ्यते केषाञ्चन पदानां। बहूनां पदानां मूलग्रन्थे विवरणं नोपलभ्यते, परन्तु व्याख्याग्रन्थेषु उपलभ्यते। तादृशपदानि अपि भवन्ति। अतः व्याख्यापि कदाचित् द्रष्टव्या भवति। मूलग्रन्थे यदि तत्रैव विवरणम् उपलभ्यते क्लेश एव नास्ति। तेषां पदानां सङ्ग्रहं तथा विवरणं वयं सुलभतया कर्तुं शक्नुमः। परन्तु यत्र येषां पदानां मूलग्रन्थे विवरणं नोपलभ्यते तत्र तु व्याख्या एव आश्रयणीया भवति, स्पष्टम्। एवं एकस्य पदस्य तत्र व्याप्तिः कीदृशी विद्यते, एवं विशालता कीदृशी विद्यते इत्यादिकं ते प्रदर्शयितुं बहूनां पदानां तत्र सङ्ग्रहं ते कृतवन्तः। प्रायः तत्र 12 वर्गाः तैः निर्मिताः सन्ति। 12 वर्गाः नाम शब्दानां कैटेगराइजेशन् इति यदि वयं कथयामः समीचीनं भवति। तर्हि वर्गीकरणं, कैटेगराइजेशन्, वर्गीकरणं तैः कृतमस्ति। तत्र 12 वर्गाः तैः स्वीकृताः सन्ति। एवं एकैकस्मिन्नपि वर्गे क्वचित् अवान्तरवर्गाः अपि उपलभ्यन्ते। तदाधारेण यदि वयं पश्यामः एते वर्गाः भवन्ति। अभिधानवर्गः, वनौषधिवर्गः, प्राणिवर्गः, राज्यवर्गः, प्रजावर्गः, उपकरणवर्गः, मानवीयवर्गः,
द्रव्यविशेषवर्गः, गुणविशेषवर्गः, क्रियाविशेषवर्गः, शरीरवर्गः, अवशिष्टपारिभाषिकपदवर्गः इति तैः 12 वर्गाः निर्मिताः सन्ति। नाम महता परिश्रमेण तैः एतत् निर्मितमस्ति। सुलभं नास्ति। कौटिल्य अर्थशास्त्रस्य ज्ञानमेव दुष्यकं। तत्रापि तत्र विशेषपरिणतिं सम्पाद्य यदि वर्गीकरणं कर्तव्यं चेत् इतोपि दुष्करमेव, तपः अपेक्षते तत्र। एवम् एवं सम्पूर्णतया यदि ग्रन्थस्य अवगतिः भवति तर्हि एव तत् कर्तुं शक्यते इति मम भाति। यतोहि तत्र अर्थविवरणमपि तैः विशिष्टरीत्या कृतमस्ति। तत् जेराक्स् आगच्छतु। अस्तु, तैः उच्यते एतेषु पदजालेषु विमर्शगोचरां कामपि दृष्टिं सरलयितुम् अविषयाणां, नाम इदानीं पादपूर्णार्थं चवयितुः चवयितुः इति इत्यादि, नाम चकार तुकार वकार वैव इत्यादि शब्दाः तत्र प्रयुज्यन्ते। तादृशलोकप्रसिद्धपदानि विहाय येषां पदानां सङ्ग्रहः अत्यावश्यकः एव शब्दाः अथवा तान्येव पदानि अत्र उच्चितानि, नाम समुच्चितानि, नाम उल्लिखितानि सन्ति इति ते प्रतिज्ञां कुर्वन्ति। एवं सङ्गृहीतेषु अपि उपदशेषु अधिकेषु वा अवसरेषु, नाम एकं पदं तैः चितं चेत् तत् एकत्रैव प्रयुक्तम् इति न भवति। प्रायः 10 वारं वा तदधिकस्थानेषु वा तैः कौटिल्येन तत्र तानि पदानि प्रयुक्तानि इति तत्र भाति। अतः तैः तत्र पुटसङ्ख्या पङ्क्तिसङ्ख्या अपि दत्ता विद्यते। कुत्र कुत्र एतत् पदं ग्रन्थे प्रयुक्तम् इति महता परिश्रमेण, नाम अधुना तु कंप्यूटर युगे गणकयन्त्रयुगे एतत् सुकरं वयं कर्तुं शक्नुमः। ट्याग् क्रियते चेत् सुलभतया वयं कुत्र कुत्र तत् पदं विद्यते इति। परन्तु स्वयं मनुष्यः एव तस्मिन् समये कंप्यूटर कार्यं कृतवान्। तथा परिश्रमः तैः विहितः विद्यते। एवं अर्थभेदे काठिन्ये वा सति तान् अर्थभेदान् तदर्थाश्च व्याख्यासाहाय्येन वयं प्रदर्शयामः इति तैः स्वयं तत्र प्रतिज्ञातमस्ति। येषाञ्च पदानां मूलग्रन्थे एव पूर्णरूपेण विवरणं दृश्यते ते च अर्थाः तथैव निरूप्यन्ते इति, तदपि तत्रैव निरूप्यन्ते तथैव निरूप्यन्ते। यतोहि तैः यः पदसङ्ग्रहः कृतः विद्यते तत्र सर्वेषां पदानाम् अर्थः न निरूप्यते। फुट्नोट् मध्ये पादटिप्पण्यां ते अर्थनिरूपणं कुर्वन्ति, तत्र सर्वेषां पदानां न कुर्वन्ति। येषां पदानां मूलेपि अर्थविवरणं नास्ति तेषामेव पदानाम् अर्थविवरणं ते पादटिप्पण्यां कुर्वन्ति। केषाञ्चन पदानां विशेषपदसमभिव्याहारेणैव अर्थः ज्ञायते। यथा अर्थज्ञानं वयं व्याकरणे वा न्याये वा यदि पश्यामः तत्र विशेषपदसमभिव्याहारेण अर्थज्ञानं भवति इति। यथा वसन्ते कोकिलः ध्वनिं करोति इत्यादि कोकिलपदस्य कथम् अर्थः ज्ञायते, कोकिलपदस्य पिकः इति अर्थज्ञानं भवति। कथम् इत्युक्ते वसन्त इति अस्ति, अनन्तरं च्यूतवृक्षः इति अस्ति। एवं च्यूतवृक्षे वसन्तकाले इति पदप्रयोगेण कोकिलशब्दस्य अर्थज्ञानं यथा भवति तद्वत् अत्रापि केषाञ्चन पदानाम् अर्थज्ञानं तावत् विशेषपदसमभिव्याहारेण, तत्र तेन सह प्रयुक्तपदानाम् अर्थज्ञानेन एतस्यापि अर्थज्ञानं भवति इति तद्दृष्ट्या तैः अर्थः निरूपितः विद्यते। यथा वृक्षविशेषः, लताविशेषः, पदार्थविशेषः, एतेषां परिचयः अधुनातनकाले अस्माकं न भवति। ये कानने निवसन्ति, अटव्यां निवसन्ति तेषामेव परिचयः भवति। अस्माकं तु लताविशेषाणां वृक्षविशेषाणां नामानि नैव ज्ञायन्ते। अतः विशेषपदसमभिव्याहारेण तेषां ज्ञानं भवति इति तैः सङ्ग्रहः प्रदर्शितः। अपि च पदस्वरूपचिन्तनम् इति तत्र भवति। वस्तुतः मूलग्रन्थे तावत् यत् पदं प्रयुक्तमस्ति तच्च पदं केवलं तदर्थनिरूपण
परतया एव न प्रयुक्तम्। वस्तुतः पदस्य अर्थः भवति, परन्तु तदर्थनिरूपणार्थमेव तत्पदं प्रयुक्तं न भवति, परन्तु तदर्थसम्बद्धम् अन्यद् वस्तु किमपि बोधयितुं तदपि पदं तत्र प्रयुक्तं भवति इति कृत्वा तत्समभिव्याहारेण एतस्य पदस्य अर्थज्ञानं भवति इति तेषाम् अनुभवः। तदेव अत्र लिखितम्। अपि तु तत्तद्वस्तुसम्बद्धवस्तूनां तत्तत् अर्थसम्बद्धवस्तुसम्बद्धवस्तूनाम् अर्थानां वा बोधनाय तत्पदानि प्रयुक्तानि भवन्ति। कानिचित् पदानि कदाचित् प्रकृतिप्रत्ययविवेचनद्वारा निरूपयितुम् अशक्यानि अपि भवन्ति कदाचित्। कथम् इत्युक्ते विद्याक्षेत्रे नाम चतुष्षष्टिकलाः सन्ति, विद्याः बह्व्यः सन्ति, तासु प्रयुक्तानां पदानां यद्यपि निर्वचनं वयं कर्तुं न शक्नुमः कदाचित्, तथा तादृश अर्थे तानि पदानि प्रयुक्तानि भवन्ति। नाम तत्र प्रायः रूढ इति वक्तुं शक्नुमः वयं। तस्मिन् अर्थे तत्पदं रूढं भवति। यदि तस्य विश्लेषणं कृत्वा यदि पश्यामः तादृश अर्थः वस्तुतः नोपलभ्यते। तादृशपदानि अपि अत्र उपलभ्यन्ते। अतः तादृशपदानाम् अर्थनिरूपणं तावत् रूढ्या एव अस्माभिः निर्वक्तव्यं भवति, प्रदर्शनीयं भवति इति। अधुना अभिधानवर्गे यथा उपवर्गाः अपि सन्ति इति मया उक्तमासीत्। अभिधानवर्गः भवति देशनामानि, गिरिनामानि, नदीनामानि, देवमानवव्यक्तिनामानि, विद्याकलानामानि इति तैः विभागः कृतः। एवं राज्यवर्गः अत्यन्तं विशिष्टः भवति। अत्यन्तं विशिष्टः वर्गः अयं भवति। अत्र ग्रामविभागः कथं कर्तव्यः, अनन्तरं शालाः कथं भवन्ति, नाम अश्वशाला, गोशाला, गजशाला, तत्र विद्यमान उपकरणानां नामानि यद्यपि वयं न जानीमः, तादृश व्यवहारः अधुना लोके नास्ति, तथापि प्राचीन अर्थशास्त्रे वा अथवा राज्यशास्त्रे वा तादृशपदानाम् उपयोगः आसीत्। अधुनापि क्वचित् तानि पदानि उपयोक्तुं शक्यन्ते। अधुनापि यदि वयं निर्माणं कुर्मः नूतनतया, तदा तानि अपि पदानि उपयोक्तुं शक्यानि भवन्ति। आवासकर्म स्थानानि, तत् प्रिण्टौट् निष्कासितं वा? ओके। एवं गृहभागाः, गृहस्य अन्तः अनेके अवयवाः भवन्ति अथवा अनेकानि अङ्गानि भवन्ति। तेषाम् अङ्गानां नाम किं भवति? बहुत्र वयम् आङ्ग्लपदमेव उपयुञ्ज्महे, परन्तु तस्य देशीयभाषायां नाम कन्नडभाषायां वा भवतु, तेलुगुभाषायां वा भवतु, मलयाळी तमिळुभाषायां वा भवतु, संस्कृतभाषायां वा भवतु, तस्य अवयवस्य नाम किम् इति वक्तुं वयं न शक्नुमः। तथा वयम् अभ्यस्ताः, आङ्ग्लप्रभावः तादृशः विद्यते भवतु नाम, तथापि तादृशपदानाम् अन्वेषणमपि अत्र वयं कर्तुं शक्नुमः। गृहनिर्माणपरिकराश्च, गृहनिर्माणे परिकराः अपेक्षन्ते, तेषां नामानि किं भवति? कृत्रिम अकृत्रिम इति। अत्र अग्रे यदि वयं तत् पश्यामः, प्रिण्टौट् दीयते, तत्र कृत्रिम अकृत्रिम विभागे विशिष्टरीत्या चाणक्येन तत्र पदानां प्रयोगः क्रियते। आश्चर्यं भवति, कथं वा एतादृशशब्दाः तेन सम्पादिताः इति, कुत्र वा सन्ति एते इति आश्चर्यं भवति। अनन्तरं भूसन्निवेशाः, अधुना प्रश्नः आसीत् खलु, अत्र उपलभ्यते अवश्यं। भूसन्निवेशाः तत्र कति प्रकारकाः भवन्ति इति अत्र अवश्यं तत्पदम् उपलभ्यते। वनानि, जलाशयाश्च इति अनेके विभागाः अत्र अन्तर्भवन्ति राज्यवर्गे। अतः अयं प्रधानवर्गः राज्यवर्गः इति। अनन्तरं प्रजावर्गः, जन्मवृत्तिभिः व्यावहारिक्यः जातयः, जन्मना वृत्त्या च जातिव्यवहारः क्रियते। तथा तादृशजातिवर्गाः कति भवन्ति इति तेन तत्र परिगणिताः सन्ति। अनन्तरं राजपुरुषाः नाम अधिकारस्थानेषु, विभिन्न अधिकारस्थानेषु विद्यमानानां नामानि, तत्र तेषां व्यवहारार्थं कीदृशं वा पदं प्रयोक्तव्यम् इत्यपि ज्ञानम् अनेन भवति।
तत्तन् मनोवाक्काय क्रिया वृत्तिगति निमित्त व्यवहार विषय विशेष निघ्नाः। एतत् बहु सुन्दरं भवति। नाम अस्माकं मनसि भावनाः आगच्छन्ति, सङ्कल्पविकल्पात्मकाः, ते विचित्राः भवन्ति, परन्तु तेषां पदेन निरूपणं कर्तुं न शक्नुमः वयं। तादृशभावनानां वा अथवा सङ्कल्पविकल्पात्मकचिन्तनानां वा नाम किं भवति इति अत्र अन्वेष्टुं शक्यते। एवं मनो वाक्काय क्रिया वृत्तिगत गति, गति नाम गमनम् इत्यादिकं, नाम स्पन्दनम् इत्यादिकम्, एतन्निमित्त व्यवहार विषय विशेष निघ्ना। अस्माकं प्रतिदिनं कश्चन व्यवहारः भवति, व्यवहारे एतानि पदानि कथं प्रयोक्तव्यानि इति वयम् अन्वेष्टुं शक्नुमः अत्र। अनन्तरं गृहोपकरणानि, साक्षात् उपभोगसाधनानि, युद्धोपकरणानि, एतानि सर्वाणि अपि अत्र उपलभ्यन्ते। अन्तिमतया तत्र भवति शारीरवर्गः इति। तत्र शरीरे विद्यमानानाम् अवयवानां, यथा वैद्यकीयशास्त्रे भवति खलु, किं शरीरशास्त्रं, शारीरिकशास्त्रं, अनाटमि खलु, एवं शरीरसंरचना शास्त्रम् इति। तत्र अनेकानि पदानि तत्र प्रयुक्तानि भवन्ति, कस्य कस्य अवयवस्य किं किं नाम भवति इत्यादिकं तत्र निरूपितम्। अनन्तरं धातुविशेषाः, लोहादीनाम्, अनन्तरं रोगभेदाः कियन्तः सन्ति इति तत्र निरूपणं। तदर्थं रोगपरिहारार्थमेव वनौषधिवर्गः अपि विद्यते, पूर्वं यदुक्तं वनौषधिवर्गः इति। एवम् आहत्य कौटलीय अर्थशास्त्रे राज्यशास्त्रं विद्यते, समाजशास्त्रं विद्यते, अनन्तरम् अर्थशास्त्रमपि। अतः कौटलीयम् अर्थशास्त्रम् इति केवलं नाममात्रं तत्, तत्र सर्वाणि शास्त्राणि तत्र उपलभ्यन्ते इति एतावदेव उक्त्वा विरमामि। अत्र अधुना चर्चा अपि भवितुम् अर्हति। तत् स्वीकृत्य कानिचित् उदाहरणानि अहं वक्तुं शक्नोमि। एव दर्शयामि, द्रष्टुं शक्यते। सूची अधिक्रमेण सूची अपि विचारादिक्रमेण यथा मया जगन्नाथ दर्शितं न सूची यत्र प्रायः इदं विद्यते तेजस् कति पदानि भवेत्, बहूनि पदानि शास्त्रे आधुनिक अर्थशास्त्रे विद्यमानानां अर्थशास्त्रम्
परिश्रम अकौण्ट् इति अकौण्ट् पीरियड् तैः परिश्रमः विद्यते कर्तव्यः। पश्य यानः यानः कलिङ्गदेश यानः प्रयुक्तः तत् कलिङ्गदेशः यानः एवं ग्रामेरुः इति अस्ति। तानि विशिष्टपदानि अपि ज्ञाने महान् क्लेशः। गौणपदन्तः गौणपदन्तः पदन्तः इति लोके अप्रसिद्धः शब्दः। विद्याकलानामानि तत्र बहूनि पदानि तां पदाकरणं मूलग्रन्थः व्याख्यानानि न केवलं मूलमात्रं टिप्पणी सहस्रशब्दाः पतिः उत्पादन परन्तु औषधिभेद औषधिभेदः औषधि नाम यद्यपि प्रगतिः प्रकर्षेण ततिः व्याप्तिः इति वक्तुं शक्यते। प्रकर्षेण व्याप्तिः इत्यस्मिन् अर्थे प्रगतिः प्रयुक्तः केनचित् पंडितेन सत्यते चेत् अङ्गीकर्तव्यं भवति। परन्तु सः औषधिभेदः इति तदैव ज्ञायते यदि वयं व्याख्यानं पश्यामः।
एवं विशिष्टशब्दाः बहुत्र विद्यन्ते। एतत् साहाय्येन वयं पुनः अस्माकं लक्ष्यं तावत् यद्यपि एतैः सङ्गृहीताः एते शब्दाः भवन्ति, परन्तु ग्रन्थस्य पङ्क्तिशः पठनं कृत्वा यदि तत्र विद्यमानपदानां पृथक् पृथक् सङ्ग्रहः क्रियते, प्रत्येकं सङ्ग्रहः क्रियते, तदा तत्र विद्यमानाः पारिभाषिकशब्दाः के इति अवगन्तुं वयं, यद्यपि प्राचीनाचार्यैः सङ्ग्रहः कृतः, तावन्त एव शब्दाः इति नास्ति, इतोपि अपरिचिताः विशिष्टार्थे प्रयुक्ताः, अपि च आधुनिक अर्थशास्त्रे विद्यमानानां पदानां समानपदानि कानि भवन्ति अन्वेषणं कर्तुम् अस्माकं लक्ष्यं तद् भवति। यतोहि मॉडर्नाइजेशन अधुना IKS इति रूपेण आधुनिकशास्त्रं भवति एकोनॉमिक्स इति। एकोनॉमिक्स मध्ये तत्र अर्थशास्त्रे कानिचित् पदानि प्रयुक्तानि प्रसिद्धानि भवन्ति अधुना लोके, परन्तु तत् समानपदानि अत्र कानि भवन्ति अर्थशास्त्रे अस्माभिः अन्वेषणं कर्तव्यं। तदा तदेव पदं स्वीकृत्य एतस्य निरूपणं कर्तव्यम्। आधुनिक अर्थशास्त्रे यत् पदं प्रयुक्तं तत्र अर्थशास्त्रज्ञैः तदेव पदम् अस्मिन् अर्थे भवितुम् अर्हति, चाणक्येन तस्मिन्नेव अर्थे इदं पदं प्रयुक्तम् इति तादृश अन्वेषणं यदि क्रियते अस्माकं परिश्रमः सार्थकः भवति। एकं पदं मया पठन् अस्मि। बहुवारं दण्डनेन यः दण्डनमपि न गणयति तदर्थम् एकं पदं प्रयुक्तम्। पठितं बहु बहुवारं दण्डनं विहितं, तथापि तस्य किमपि नास्ति, सः एन्जाय् करोति। दण्डनम् इत्युक्ते जैल् गमनं नाम तस्य आनन्दः, तादृशशब्दः तत्र प्रयुक्तः अस्ति। नाम तादृशशब्दाः अत्र विशिष्ट अर्थे प्रयुक्तः अलमिति भाति। एतत् प्रिण्ट् दीयते, भवन्तः एव यदि पश्यन्ति अवश्यम् आनन्दम् अनुभवन्ति। अलं खलु। प्रायः कौटिल्य अर्थशास्त्रस्य अवलोकनार्थम् अवकाशं कल्पितवन्तः एते, तदर्थम् एतेषां कृते धन्यवादाः वितीर्यन्ते मया। परिश्रमः भवतां वर्तते, अतः भवतां कृते धन्यवादाः। अस्माभिः एकेन वाक्येन समाप्यते, परन्तु भवद्भिः एतावत्पर्यन्तं वक्तुं परिश्रमः अवश्यं करणीयो भवति। तदर्थम् आचार्येभ्यः धन्यवादाः। भिन्नभिन्नवर्गैः अर्थशास्त्रं विभक्तम् इति आचार्यैः तत्र सप्रमाणं निरूपितं। बहूनि उदाहरणानि तत्काले तस्मिन् समये कथं तत्र कौटिल्येन व्युत्पादितानि इति अथवा प्रतिपादितानि इति वयं कदाचित् ऊहितुमपि न शक्नुमः, परन्तु तान् शब्दान् यदि इदानीं पुनः स्वीकृत्य प्रचारे आनयामः तर्हि विद्यमानाः शब्दाः लोके प्रयुक्ताः भविष्यन्ति। दण्डखेदी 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 दण्डं खेदयति, स्वयं न खिद्यति। स्वयं न खिद्यते। दण्डास्वादी वर्तते सः। दण्डखेदी। एवम् एतादृशाः विशिष्टाः शब्दाः तत्र सन्ति। अस्माकं मुख्यम् उद्देश्यं, मुख्यं कार्यम् एतदेव अस्ति। सम्प्रति अहं तत्र यशस्वी महाभागान् अनुरुन्धे नारायणमहोदयानां सम्माननं कुर्वन्तु इति। अस्माभिः
बहुभ्यः दिनेभ्यः अत्र कार्यशालानिमित्तं योजना कृता आसीत्, अतः तत्र महोदयानां महद् योगदानं वर्तते। अतः नारायणमहोदयेभ्यः अत्यन्तं धन्यवादाः। न अत्र अस्ति। आचार्येभ्यः धन्यवादाः। एवमेव अग्रेपि अस्माकं सारस्वतकर्मणि भवन्तः सहयोगं यच्छन्तु इति कुर्वन्ति एव। अतः धन्यवादाः। एव विभाग एकं सत्रं जातम्। इदानीं पुनः तत्र गणशः कार्यं वर्तते। 1 घण्टा नास्ति, 45 मिनिट्स्, सार्धपञ्चवादनपर्यन्तं अर्धघण्टा वर्तते। किञ्चित् अल्पारम्भः क्षेमकरः इति कृत्वा अर्थशास्त्र